नमस्काराः। आरम्भं कुर्मः। I hope my audio and video are clear. In case there is a problem, please let me know in the chat. वन्दे तं मदवारणेन्द्रवदनं मद्भागधेयाकृतिं शुण्डादण्डसुचा आयान्तरायामयान् विद्राव्यप्रणतिप्रसन्नहृदयो योऽनुक्त एव स्वयं रक्षत्यन्वहमात्मनोतिविरुदं वैद्येशपुत्राभिधम्। पूर्वस्यां कक्ष्यानि तेषां पुनस्मारणं कुर्मः। कृत्वा अद्यतनीये पाठे प्रविशामः। अथ अत्यष्टिः इति सप्तदशाक्षरा वृत्तिः। तस्यां हरिणी इति वृत्तं। रसयुगहयैर्सौम्रौ श्लौगो यदा हरिणी तदा। हरिण्याः उदाहरणं व्यधितसविधिर्नेत्रं नीत्वा ध्रुवं हरिणीगणात् व्रजमृगदृशां सन्दोहस्योल्लसन्नयनश्रियं यदयमनिशं दूर्वाश्यामे मुरारिकलेवरे व्यकिरदधिकं बद्धाकाङ्क्षे विलोलविलोचनम्। अग्रिमा मन्दाक्रान्त अत्यष्ट्यामेव अस्याः अन्तर्भावः। मन्दाक्रान्ता जलधिषडगैर्भौ नतौ ताद्गुरु चेत्। मन्दाक्रान्ता प्रेमालापैः प्रियवितरणैः प्रीणितालिङ्गनाद्यैः मन्दाक्रान्ता तदनुनियतं पश्यतामेति बाला। एवं सुधया राधिकाया सखीनां प्रीतः पायात् स्मितसुवदनो देवकीनन्दनो नः। गुरुर् नकुटकम् इति वृत्तस्य नाम। हयदशभिर्नजौ भज जला गुरुर्नकुटकम्। अस्य उदाहरणं निज भुजजैर्विशालगुणविक्रमकीर्तिभरैः प्रविदधता सुधां शुधवलं भवता भुवनं। कथय कथं कृतेयमतिरागवती जनता चरितमपूर्वमेव तव कस्य नर्कुटकृत्। मुनिगुहार्णवैः कृतयति वद कोकिलम् लसदरुणे क्षणं मधुरभाषणमोदकरम् मधुसमयागमे सरसकेलिभिरुल्लसितम् अलिललितद्युतिं रविसुतावनकोकिलकम् ननु कलयामि तं सखि सदा हृदि नन्दसुतम्। स्याद्भूरर्त्वश्वैः कुसुमलतावेल्लितां तौ नयौ यौ क्रीडत्कालिन्दी ललितलहरी वारिभिर्दक्षिणात्यैर्वातैः खेलद्भिः कुसुमितलतावेल्लिता मन्दमन्दं भृङ्गालीगीतैः किसलयकरोल्लासितैर्लास्यलक्ष्मीं तन्वानाचेतो रभसतरलं चक्रपाणेश्चकार। सूर्या अतिधृतिः सूर्याश्वैर्मसजस्तथा सगुरवः शार्दूलविक्रीडितम् आवासो विपिनायते प्रियसखी मालापि जालायते तापोऽपि श्वसितेन दावदहन ज्वाला कलापायते सापि त्वद्विरहेण हन्त हरिणीरूप
उत्पायते हा कथं कन्दर्पोऽपि यमायते विरचयन् शार्दूलविक्रीडितम्। एतावत्पर्यन्तं गतवर्गे अधीतम्। अधुना अग्रिमा जातिः कृतिः। एषा 20 जातिः। प्रतिपादं 20 अक्षराणि भवन्ति अस्याम्। ज्ञेया सप्ताश्वषड्भिर्मरभनययुता भ्लौगसुवदना। ज्ञेया सप्ताश्वषड्भिर्मरभनययुता भ्लौगसुवदना। सुवदना इति वृत्तस्य नाम। सप्त अश्व षड्भिः सप्त अश्वाः सप्ताश्व षड्भिः सप्तभिः षड्भिश्च अस्यां यतिः भवति। अथवा सप्तभिः पुनः सप्तभिः षड्भिः यतिः भवति इति मन्ये। सप्त शब्देन सप्तसङ्ख्या बोध्यते। पुनः अश्वशब्दः अस्ति, अश्वशब्देनापि सप्तसङ्ख्या एव बोध्यते। पुनः एकः षड्भिः इति षट्सङ्ख्याबोधकं पदमपि अत्र वर्तते। तस्मात् सप्त सप्त षट् अत्र यतिः भवति। उदाहरणं पश्यामः। प्रत्याहृत्येन्द्रियाणि सप्तमाक्षरानन्तरं यतिः। त्वदितरविषयान्नासाग्रनयना। त्वदितरविषया अत्रापि यतिः। नासाग्रनयना। त्वां ध्यायन्ति निकुञ्जे परतरपुरुषं यतिः। हर्षोत्थपुलका आनन्दाश्रुप्लुताक्षी यतिः। वसति सुवदना योगैकरसिका कामार्तिं त्यक्तु कामा ननु। कामार्तिं त्यक्तु कामा ननु नरकरिपो। पुनः यतिः। राधा मम सखी। पुनः पठामः। प्रत्याहृत्येन्द्रियाणि त्वदितरविषयान्नासाग्रनयना। त्वां ध्यायन्ति निकुञ्जे परतरपुरुषं। हर्षोत्थपुलका आनन्दाश्रुप्लुताक्षी वसति सुवदना योगैकरसिका। यतिः भवेत्, परन्तु एवमेव रचितं वर्तते पद्यं। योगैकरसिका कामार्तिं त्यक्तु कामा ननु नरकरिपो। राधा मम सखी। क्षम्यताम्, अत्र एव यतिः भवति। वसति सुवदना अत्र यतिः सम्यगेव निबद्धं। योगैकरसिका कामार्तिं त्यक्तु कामा ननु नरकरिपो। राधा मम सखी। के गणाः अत्र? प्रत्याहृत् अत्र मगणः। त्येन्द्रिया रगणः मध्यलघुः रगणः। नित्वदि भगणः आदिगुरुः नगणः। तरवि शयान्ना यगणः आदिगुरुः यः। साग्रन पुनः आदिगुरुः भः। यना एकः लघुः अन्ते च एकः गुरुः इत्येव अत्र क्रमः। सुवदना इति नाम अत्र वर्तते। कः अर्थः? बहु सुलभमेव पद्यं। मम सखी राधा एतादृशी वर्तते। अस्याः स्थितिः, राधायाः स्थितिः कथं वर्तते इति कापि सखी कृष्णं प्रति वदति। राधायाः दशां वर्णयति। कथम् अस्ति राधा? प्रत्याहृत्येन्द्रियाणि। तस्याः इन्द्रियाणि प्रत्याहृतानि नाम न बहिर्मुखानि परन्तु अन्तर्मुखीकृतानि। सर्वाण्यपि इन्द्रियाणि प्रायेण इन्द्रियाणि बहिः वर्तमानेषु विषयेषु तत्र रमन्ति खलु, परन्तु अस्याः इन्द्रियाणि कथं सन्ति? सर्वम् अनया प्रत्याहृतानि नाम अन्तर्मुखीकृतानि। कस्मात्? त्वदितरविषयात्। त्वदितर लोके तेभ्यः
प्रत्याहृतानि अस्याः इन्द्रियाणि। नासाग्रनयना नाम एषा योगं कुर्वती अस्ति, तस्मादेव सा नासाग्रनयना। अत्र नासिकायाः अग्रभागे तस्याः सर्वमपि ध्यानं वर्तते, तादृशी सा ध्यानमग्ना वर्तते। त्वां ध्यायन्ती, कुत्र अस्ति? निकुञ्जे। त्वं कः? परतरपुरुषः, परतरपुरुषं त्वां ध्यायन्ती हर्षोत्थपुलका। तव ध्यानमात्रेण सा उत्पन्नरोमाञ्चा वर्तते, हर्षोत्थपुलका अस्ति, आनन्दाश्रुप्लुक्षी। तस्याः नयनाभ्याम् अश्रूणि स्रवन्ति। वसति सुवदना, सा एतादृशी सती वसति, सुवदना अस्ति सा। योगैकरसिका, योगैकलीना, योगमग्ना, तव ध्याने मग्ना, कामार्तिं त्यक्तु कामा। किमर्थम् एतत् सर्वं सा करोति इति चेत् कामार्तिं, मदनरोगेण पीडिता अस्ति सा। यतोहि तव विरहे सा कामार्ति पीडिता अस्ति। कामार्तिं, तस्य पीडां त्यक्तु कामा, एतत् सर्वं करोति सा। तादृशी सा राधा मम सखी इति। हे नरकरिपो, कृष्णः नरकरिपुः, तस्मात् हे नरकरिपो इति कृष्णं सम्बोधयन् राधायाः दशां कापि सखी वर्णयति। एकवारं पुनः पठामः। प्रत्याहृत्येन्द्रियाणि त्वदितरविषयान् नासाग्रनयना, त्वां ध्यायन्ति निकुञ्जे परतरपुरुषं हर्षोत्थपुलका। आनन्दाश्रुप्लुताक्षी वसति सुवदना, योगैकरसिका, कामार्तिं त्यक्तु कामा, ननु नरकरिपो राधा मम सखी। सुवदनायाः उदाहरणम् एतत्। अग्रिमं अग्रिमा जातिः प्रकृतिः। इदानीम् अधुना वयं प्रकृत्याः उदाहरणानि पश्यामः। प्रकृत्यां प्रतिपादं 21 अक्षराणि भवन्ति। अत्र प्रकृत्यां बहु प्रसिद्धा एषा श्रद्धरा, बहु प्रसिद्धं साहित्ये बहुत्र अस्याः उपदिश्यते। श्रद्धरा, किं लक्षणं श्रद्धरायाः? म्रभ्नैर्यानां क्रमेण त्रिमुनियतियुता श्रद्धरा कीर्तितेयम्। म्रभ्रैर्यानां क्रमेण त्रिमुनियतियुता श्रद्धरा कीर्तितेयम्। इयं श्रद्धरा कीर्तिता। म्रभ्नैः यानां क्रमेण त्रिमुनियतियुता नाम त्रिमुनि, मुनयः सप्त, तस्मात् त्रिमुनियतिः नाम त्रिवारं, सप्तसु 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 च एषा यतिमती। अस्याः उदाहरणं पश्यामः। व्याकोशेन्दीवराभा कनककशलसत्पीतवासा सुहासा, बर्हैरुच्चन्द्रकान्तैर्वलयितचिकुरा, चारुकर्णावतंसा, अंसव्यासक्तवंशी ध्वनिसुखितजगद्वल्लवीभिर्लसन्ती। मूर्तिर्गोपस्य विष्णोरवतु जगति नः मूर्तिर्गोपस्य विष्णोरवतु जगति नः श्रद्धरा हरिहारा। के गणाः सन्ति अत्र पश्यन्तु। अंसव्या सर्वगुरुः मगणः, ततः मध्यलघुः रः सक्तवम् अत्र रगणः, शीध्वनि आदिगुरुः भगणः, सुखीत नगणः, जगद्दु यगणः, लवीभिर् पुनः आदिगुरुः यगणः, लसन्ति पुनः यगणः। अत्र कः क्रमः? मगणः, रगणः, नगणद्वयम्, आम् नगणद्वयं, ततः क्षम्यताम् मगणः,
एकः रगणः, एकः भगणः, ततः एकः नगणः, यगणः, पुनः त्रयो यगणाः। अन्ते त्रयः यगणाः सन्ति। अयमपि आदिलघुः, आदिलघुः, अयमपि आदिलघुः, त्रयः यगणाः। ततः पूर्वम् एकः नगणः, ततः पूर्वं भगणः, रगणः, आदौ एकः मगणः इत्येव स्रग्धरायां क्रमः भवति। श्लोकस्यास्य कः अर्थः इति पश्यामः। व्याकोशेन्दीवराभा, कस्याः वर्णनं क्रियते? व्याकोशेन्दीवराभा कनककशलसत्पीतवासाः सुहासा बर्हैरुच्चन्द्रकान्तैः वलयितचिकुरा सर्वाणि स्त्रीलिङ्गान्तानि विशेषणानि। चारुकर्णावतंसा अंसव्यासक्तवंशी ध्वनिसुखितजगद्वल्लवीभिर्लसन्ती मूर्तिः गोपस्य विष्णोः अवतु जगति नः स्रग्धरा हारिहारा। गोपस्य विष्णोः मूर्तिः नाम कृष्णस्य, सः एव किल गोपः, गोपस्य विष्णोः नाम कृष्णस्य, गोपालकस्य कृष्णस्य मूर्तिः सा कीदृशी? स्रग्धरा, तस्याः गले एकः सुन्दरा माला अस्ति, स्रक् अस्ति, तस्मात् सा मूर्तिः स्रग्धरा। हारिहारा, हारयुक्ता, तस्मात् हारा, हारिहारा नाम बहु सा हारं सः हारः बहु सुन्दरः वर्तते, तस्मात् हारि, मनोहारि हारयुक्ता स्रग्धरा माला सहिता एषा गोपस्य मूर्तिः जगति नः अवतु, अस्मान् पातु। पुनः एषा मूर्तिः कीदृशी? व्याकोश इन्दीवराभा नाम इन्दीवरं नाम नीलकमलं, तस्याः कान्तिः इव अस्याः मूर्तेः अपि कान्तिः वर्तते, तस्मात् व्याकोश इन्दीवरं नाम विकसित इन्दीवरम् इत्यर्थः। फुल्लित इन्दीवरस्य नीलकमलस्य या कान्तिः भवति तेन सदृशी कान्तिः अस्याः मूर्तेः वर्तते। व्याकोशेन्दीवराभा कनककशलसत् पीतवासाः, पीतवासाः नाम पीतवस्त्रेण पीतवस्त्रं धरन्ती वर्तते एषा मूर्तिः। तस्मात् कनककशलसत् पीतवासाः, पीतवस्त्रं तत् पीतवासः कथं वर्तते इति चेत् कनककशलसत् वर्तते, नाम कश नाम स्वर्णरेखा, स्वर्णरेखया शोभमान पीतवस्त्रं, वस्त्रं पीतम् अस्ति, कनककशलसत् वर्तते नाम स्वर्णरेखया ज्वलति शोभते, तादृश पीतवास संपन्ना मूर्तिः। सुहासा मन्दहास सहिता बर्हैरुच्चन्द्रकान्तैः वलयितचिकुरा नाम तस्याः मूर्तेः चिकुराः नाम केशाः बर्हपिच्छैः वलयिताः नाम बर्हपिच्छैः बद्धाः। चारुकर्णावतंसा कर्णाभरणं यद्वर्तते तस्याः मूर्तेः तदपि चारु अस्ति, चारुकर्णावतंसा चारुकर्णाभरणयुक्ता अंसव्यासक्त वंशी ध्वनिसुखित जगत् नाम समस्तमपि जगत् वंशीध्वनिना सुखितं नाम वंशीध्वनिना मुरलीनादेन सन्तोषितं। तद् मुरली अस्ति, तस्य मूर्तेः कृष्णस्य मूर्तेः अंसव्यासक्तं वर्तते। अंसः नाम स्कन्धः, स्कन्धदेशे विद्यमानं यत् वंशः, वंशीनालः, तस्य ध्वनिना समस्तमपि जगत् सन्तोषितं सुखितं। वल्लवीभिः लसन्ति, एषा मूर्ति, एषा कृष्णस्य मूर्तिः वल्लवीभिः गोपीभिः शोभमाना वर्तते, तादृशी विष्णोः मूर्तिः नः अवतु इति प्रार्थना। एकवारं पुनः पठामः। स्रग्धरा व्याकोशेन्दीवराभा यतिः कनककशलसत्पीतवासाः सुहासाः। अत्र पुनः
कुत्र यतिः भवेत् अत्र लसत् अत्र यतिः कनककशलसत् पीतवा रुचन्द्रैः वलयितचिकुरा चारुकर्णावतंसा अंसव्यासक्तवंशी ध्वनिसुखितजगद्वल्लवी ध्वनिसुखितजगत् इति यतिः वल्लवीभिर्लसन्ति मूर्तिर्गोपस्य विष्णोरवतु जगति नः स्रग्धरा हारिहारा अग्रिमा आकृतिः अस्यां जातौ प्रतिपादं 22 अक्षराणि भवन्ति आकृत्यां भद्रकमिति वृत्तस्य नाम भ्रौ नरनारनावथ गुरुर्दिगर्कविरमं हि भद्रकमिति भ्रौ नरनारनावथ गुरुर्दिगर्कविरमं हि भद्रकमिति भ्रौ अनेन भगण रगणौ बोध्येते ततः नगणः रगणः नगणः रगणः नगणः रनौ रनौ अथ गुरुः अन्ते एकः गुरुः दिगर्कविरमं नाम दिक् दश दिशः सन्ति तस्मात् दशभिः अर्कः नाम सूर्यः 12 आदित्याः सन्ति तस्मात् दशभिः 12 च यतिः भवति वृत्तस्य भद्रकम् इति नाम उदाहरणम् भद्रकगीतिभिः सकृदपि स्तुवन्ति भवये भवन्तमनघं भक्तिभरावनम्रशिरसः प्रणम्य तव पादयोः सुकृतिनः ते परमेश्वरस्य क्षम्यताम् ते परमेश्वरस्य पदवीमवाप्य सुखमाप्नुवन्ति विपुलं मर्त्यभुवं स्पृशन्ति न पुनर्मनोहरसुराङ्वृताः 2 3 4 5 6 7 8 9 10 अत्र यतिः भवेत् क्षम्यताम् भद्रकगीतिभिः सकृदपि यतिः स्तुवन्ति भवये पुनः कुत्र 12 क्षम्यताम् अत्र यतिः अन्ते अन्ते यतिः क्षम्यताम् just got confused भद्रकगीतिभिः सकृदपि यतिः स्तुवन्ति भवये भवन्तमनघं भक्तिभरावनम्रशिरसः प्रणम्य तव पादयोः सुकृतिनः ते परमेश्वरस्य पदवीमवाप्य सुखमाप्नुवन्ति विपुलं मर्त्यभुवं स्पृशन्ति न पुनर्मनोहरसुराङ्गना परिवृताः ये गणः भद्रक आदिगुरुः भः गीतिभिः भ्रौ इत्यत्र अस्ति तस्मात् रगणः भगण रगणौ ततः सकृद नगणः सर्वलघुः पिस्तुव मध्यलघुः रगणः तिभव सर्वलघुः रगणः ये भव मध्यलघुः रगणः तमन सर्वलघुः नगणः अन्ते एकः गुरुः इत्येव अत्र क्रमः कः अर्थः सुलभः इत्येव भाति भद्रकगीतिभिः सकृदपि सकृदपि भद्रकगीतिभिः मङ्गलगीतैः सकृदपि सकृदपि नाम एकवारमपि भवन्तम् अनघं ये स्तुवन्ति भवन्तम् अनघं
ये स्तुवन्ति किमर्थं भवये भवये नाम अभ्युदये श्रेयसे इत्यर्थः भवये श्रेयसे यः भवन्तं एकवारमपि मङ्गलगीतिभिः तव स्तुतिं यः करोति भक्तिभरावनम्रशिरसः प्रणम्य तव पादयोः सुकृतिनः कथं कुर्वन्ति तव पादयोः प्रणम्य सुकृतिनः पुण्यशालिनः भक्तिभर अवनम्रशिरसः सन्तः ये नम्रशिरस्काः ये भक्ताः मङ्गलगीतिभिः तव स्तुतिं कुर्वन्ति ते परमेश्वरस्य पदवीम् अवाप्य परमेश्वरस्य पदवीं ते सुखमाप्नुवन्ति किमपि अन्यत् नास्ति मर्त्यभुवं पुनः न स्पृशन्ति अत्र कदाचिदपि पुनः न आगच्छन्ति मनोहर सुरांगना परिवृताः स्वर्गेषु ते रमन्ते तस्मात् मनोहर सुरांगना परिवृताः ते सर्वेऽपि कदापि मर्त्यभुवं नैव स्पृशन्ति इत्यर्थः बहु सुलभः भद्रकगीतिभिः सकृदपि स्तुवन्ति भवये भवन्तमनघं भक्तिभरावनम्रशिरसः शिरसः प्रणम्य तव सुकृतिनः ते परमेश्वरस्य पदवीमवाप्य सुखमाप्नुवन्ति विपुलं मर्त्यभुवं स्पृशन्ति न पुनः मनोहर सुरांगना परिवृताः क्षम्यतां मया किमुक्तम् सुखं प्राप्नुवन्ति इत्युक्तं परन्तु विपुलं सुखं प्राप्नुवन्ति अधिकं सुखम् अत्यधिकं सुखं ते प्राप्नुवन्ति मर्त्यभुवं न स्पृशन्ति इत्यर्थः अग्रिमः विकृतिः इति अग्रिमा जातिः विकृत्यां मत्ता क्रीडा इति वृत्तस्य नाम मत्ता क्रीडा मौत्नौ नौ नल्गिति भवति वसुशरदशयति युता मत्ताक्नौ नौ नल्गिति भा अस्यां कुत्र यतिः वसुशरदशयति युता त्रिवारं यतिः भवति वसवः अष्टौ वसवः प्रसिद्धाः मन्मथस्य शराः पञ्च तस्मात् अष्टभिः पञ्चभिः पादस्य अन्ते दशभिः च यतियुता एषा मत्ता क्रीडा इत्यर्थः क्षम्यताम् अस्याः उदाहरणम् हृद्यं मद्यं पीत्वा नारी यतिः स्खलितगतिरतिशयरसिकहृदया मत्ता क्रीडा लोलैरङ्गैर्विभजनमनसि कुरुते वीतव्रीडाश्लीलालापैः श्रवणसुख सुभगसुललितवचना नृत्यैर्गीतैर्भ्रूविक्षेपैः कलमणित विविध विहगकुलरुतैः एकवारं पुनः पठामि नारी स्खलितगतिः. So according to the Yati Niyama, we have a small pause here, but Skalitagatihi. But then if we do that, what will happen is this will turn into a guru. Skalitagatiratishayarasika hridaya matta krida lolairangai mudamakhila vitajana manasi kurute
परन्तु मुदम् अखिलविटजनमनसि इति दीर्घं समस्तं पदमेव। वीतव्रीडाश्लीलालापैः श्रवणसुखसुललितवचना नृत्यैर्गीतैर्भ्रूविक्षेपैः कलमणितविविधविहगकुलरुतैः। It's a very funny verse. हृद्यं मद्यं पीत्वा नारी, कापि नारी हृद्यं मद्यं पीत्वा मद्यपानं कृत्वा कथम् आचरति इति कस्याश्चित् नार्याः वर्णनं। सा कथं मद्यपानं कृत्वा प्रवर्तते, कथं भवति सा स्खलितगतिः, तस्याः गतिः स्खलिता भवति। अतिशय रसिकहृदया, बहु तस्याः मनसि रसिकभावः, नाम अत्र रतेः विषये उच्यते। तादृशः तत्र ज्वालनं भवति मद्यपानेन, तस्मादेव सा अतिरसिकहृदया भविष्यति मद्यपानानन्तरं। मत्ता क्रीडा लोलैः अङ्गैः, तस्याः अङ्गानि लोलानि सन्ति। मुदम् अखिलविटजन मनसि कुरुते, अखिलविटजनाः, विटजनाः नाम विटः नाम कापि कामी अथवा प्रेमी कापि, तादृशानां जनानां मनस्सु मुदं कुरुते, एतादृशं प्रवर्तनं कृत्वा एषा नारी अखिलविटजन मनसि मुदम् उत्पादयति। वीतव्रीडा, सा व्रीडां, तस्याः व्रीडा वीता नाम सा त्यक्तलज्जा, त्यक्तलज्जा सती सा किं करोति, अश्लील आलापैः, अश्लील आलापः नाम वल्गर् आलापः इति वक्तुं शक्यते। अश्लील आलापैः, अश्लीलवचनैः श्रवणसुभगसुललितवचना, तस्याः वचनानि अश्लीलानि एव, तथापि श्रवणसुखकराणि सन्ति। कस्य? विटजनस्य, विटजनानाम् अथवा सुललितवचना। नृत्यैः गीतैः भ्रूविक्षेपैः, तस्याः भ्रूविक्षेपैः नृत्यैः गीतैः च कलमणितविविधविहगकुलरुतैः सा कीदृशान् शब्दान् जनयति चेत् विविधविहगकुलरुतिः, ऋतं नाम शब्दम् अथवा नादः, विविधानां विहगानां नादान् सा जनयति। तादृशी सर्वेषां विटजनानाम् आनन्दम् उत्पादयति इत्यर्थः। मद्यं पीत्वा नारी, मत्ता क्रीडा इति वृत्तस्य नाम अपि आगतम्। हृद्यं मद्यं पीत्वा नारी स्खलितगतिरतिशयरसिकहृदया, मत्ता क्रीडा लोलैरङ्गैर्मुदमखिलविटजनमनसि कुरुते। वीतव्रीडाश्लीलालापैः श्रवणसुखसुभगसुललितवचना, नृत्यैर्गीतैर्भ्रूविक्षेपैः कलमणितविविधविहगकुलरुतैः। अग्रिमा जातिः संकृतिः इति जातेः। अस्यां प्रतिपादं 24 अत्र तन्वी वृत्तस्य नाम। भूतमुनीनैर्यतिरिह भतनाः स्पौभनयाश्च यदि भवति तन्वी। तन्व्यां कुत्र यतिः? भूतानि 5, मुनयः 7, इनाः, इनः नाम सूर्यः, तस्मादेव सूर्यकान्तमणेः अपरं नाम भवति इनकान्तः इति। इनकान्तमणिः, इनः नाम सूर्यः। आदित्यः, कति आदित्याः? 12 आदित्याः सन्ति, तस्मात् 5, 7, 12 एतेषु यतिः भवति। पद्यं पठामः।
माधवमुग्धैः मधुकरविरुतैः कोकिलकूजितमलयसमीरैः कम्पमुपेता मलयजसलिलैः प्लावनतोऽप्यविगततनुदाः पद्मपलाशैः विरचितशयनादेहजसञ्ज्वरभरपरिदूनैः निःश्वसति सा मुहुरति परुषं ध्यानलये तव निवसति तन्वी। पुनः माधवमुग्धैर्मधुकरविरुतैः कोकिलकूजितमलयसमीरैः कम्पमुपेता मलयजसलिलैः प्लावनतोऽप्यविगततनुदाः पद्मपलाशैर्विरचितशयना देहजसंज्वरभरपरिदूनैः निःश्वसति सा मुहुरति परुषं ध्यानलये तव निवसति तन्वी। अत्र के गणाः? भतनाः स्फौफनयाश्च। माधव अत्र कः गणः? आदिगुरुः भगणः। तथा मुग्धैः मुग्धैर्म अत्र अन्तलघुः तगणः। मुग्धैर्म अन्तलघुः तगणः। धूकर नगणः। भतनाः ततः एकः सगणः एकश्च भगणः। विरुतैः अन्तगुरुः सः। कोकिल कोकिल आदिगुरुः भगणः। कूजित पुनः एकः भगणः। स्भौ भनयाश्च तस्मात् कूजित भगणः। मलय नगणः। समीरैः आदिलघुः यगणः। भगणः तगणः नगणः सगणः भगण भगणौ एकः नगणः अन्ते यगणः एकः इति तन्व्याः लक्षणम्। कः अर्थः श्लोकस्य? हे माधव इति पुनः सखी कृष्णं प्रति राधायाः विषये वदति। हे माधव मुग्धैः मधुकरविरुतैः कोकिलकूजितमलयसमीरैः कम्पमुपेता। मलयसमीरः मलयमारुतः प्रायेण सुखकरः आनन्ददायकः एव भवति। कीदृशः? कोकिलकूजितमलयसमीरः मधुकर मुग्धैः धुकरविरुतैः मलयसमीरैः मुग्धैः मधुकरैः विरुतैः नाम अस्मिन् प्रदेशे मधुकराः शब्दं कुर्वन्तः सन्ति, कोकिलाः अपि कूजन्ति। तादृश मधुकर कोकिल शब्दयुक्त मलयसमीरः मलयमारुतः तेन अथवा तैः मलयमारुतैः एषा कम्पमुपेता। एषः मारुतः कम्पं जनयति। अस्याः विषये मात्रम् एतादृशं तत्र प्रायेण वायुः सुखकरः एव भवति, परन्तु अस्यां एषा कम्पमुपेता। मलयजसलिलैः प्लावनतः अपि अविगततनुदाः। अस्याः तनुः मदनज्वरेण पीडिता एषा तनौ दाहमनुभवति। तस्मात् सा किं करोति? मलयजसलिलैः मलयजः न चन्दनं मलयजसलिलैः चन्दनसलिले एषा आत्मानं निमज्जयति। तथापि मलयजसलिलैः प्लावनतः अपि तत्र निमज्जनादपि अविगततनुदाः। अस्याः तनोः दाहः यः वर्तते सः पुनः वर्धते एव, परन्तु न अपगच्छति इति अर्थः। अविगततनुदा पद्मपलाशैः विरचितशयना। अस्याः शयनं अतिकोमलैः
पद्मपत्रैः विरचितं वर्तते। तादृश पद्मपलाशैः विरचितशयना देहजसंज्वरभरपरिधूनैः अस्य शरीरज संज्वर ज्वर भरेण तस्य भारेण परिदूनैः परिक्लिष्टैः मुहुः अतिपरुषं निश्वसति। नाम तस्याः श्वासः अपि बहु परुषः वर्तते। तव ध्यानलये तव ध्याने मग्ना सती सा कथमपि जीवति इति राधायाः वर्णनं करोति कापि सखी। माधवमुग्धैः मधुकरविरुतैः कोकिलकूजितमलयसमीरैः कम्पमुपेता मलयजसलिलैः प्लावनतोऽप्यविगततनुदाः पद्मपलाशैः विरचितशयना देहजसंज्वरभरपरिदूनैः निश्वसति सा मुहुरतिपरुषं ध्यानलये तव निवसति तन्वी। अग्रिमा जातिः अतिकृतिः। अतिकृतिः तस्यां क्रौञ्चपदा इति वृत्तं। क्रौञ्चपदा भूमौ स्भौ ननना गाविपुषर गाविषुशरवसुमुनिविरतिरिह भवेत्। बहु दीर्घं वृत्तं। प्रतिपादं 25 अक्षराणि भवन्ति। कुत्र यतिः इषवः 5, ततः शराः 5, वसवः 8 वसवः सन्ति, 7 मुनयः सन्ति। तस्मात् 5सु 5सु 8सु 7सु च यतिः भवति। कुत्र कुत्र भवति? क्रौञ्चपदाली यतिः, चित्रिततीरा यतिः, मदकल पुनः 8सु मदकल खगकुल कलकलरुचिरा फुल्लसरोज श्रेणिविलासा मधुमुदित मधुप रवरभसकरी फेन विलास प्रोज्वलहासा ललितलहरिभर पुलकितसुतनुः पश्य हरे सौ कस्य न चेतो हरति तरलगतिरहिमकिरणजा। क्रौञ्चपदाली क्रौञ्चपदा इति वृत्तस्य नाम आगतम्। कः अर्थः वृत्तस्य? पुनः कृष्णं प्रति एव सर्वाण्यपि पद्यानि सन्ति। कृष्णं प्रति कापि सखी पुनः गोपी वदति, पश्य हरे, हे कृष्ण पश्य, कस्य चेतः न हरति, तरलगतिः चञ्चलगतिः चञ्चलगतियुक्ता का अहिमकिरणजा। अहिमकिरणः कः? हिमकिरणः चन्द्रः, अहिमकिरणः चण्डकिरणः सूर्यः। अहिमकिरणजा सूर्यजा, तरणिजा यमुना, कालिन्दी। अस्याः एव बहूनि नामानि अस्माभिः दृष्टानि। अहिमकिरणजा नाम यमुना। हे हरे पश्य, एषा अहिमकिरणजा तरलगतिः चञ्चलगतियुक्ता एषा यमुना कस्य मनः न हरति? कीदृशी एषा अहिमकिरणजा? क्रौञ्चपदाली चित्रिततीरा। अस्याः तीरः क्रौञ्चपक्षिणः सन्ति। तेषां क्रौञ्चपक्षिणां पदानाम् आली नाम पङ्क्तिः चित्रितं वर्तते। तस्माद् एषा क्रौञ्चपदाली चित्रिततीरा मदकल खगकुल कलकल रुचिरा। बहु रुचिरा, बहु मनोहारिणी वर्तते एषा। कथम्? अस्याः कुले मदकल खगकुल बहवः पक्षिणः सन्ति तस्याः कुले। न केवलं पक्षिणः, पक्षिणां कुलानि सन्ति, बहूनि पक्षिकुलानि। तस्मात् तेषां कलकल शब्दैः बहु रुचिरा वर्तते एषा
अहिमकिरणजा फुल्ल सरोज श्रेणी विलास फुल्लित विकसित पद्मश्रेणिभिः विलसिता पद्मश्रेणी विलासा मधुमुदित मधुप रव रभसकरी रभसकरी नाम हर्षप्रदायिनी केन मधुमुदित मधुना मुदितेन मधुपेन मधुना मुदितैः मधुपैः मधुना मुदितानां मधुपानां शब्दैः मधुरव तेषां शब्दैः रभसकरी सर्वत्र यमुनाकूले मधुमुदित मधुपानां ध्वनिः श्रूयते तेषां ध्वनिः श्रूयते तद्ध्वनिद्वारा सर्वान् आनन्दयति एषा हिमकिरणजा फेनविलास प्रोज्वलहासा यमुनां वयं पश्यामः चेत् तत्र फेनः दृश्यते फेनः नाम फोम सा अति वेगेन आगच्छति तस्मात् सर्वत्र तस्यां फेनः दृश्यते सः फेनः एव सः यदा यमुना वेगेन आगच्छति सा कथम् भाति फेनविलास प्रोज्वलहासा सा सम्यक् हसन्ती आगच्छति तस्याः एव तस्याः हासः इति वर्णयति ललिततल हरिभर पुलकित सुतनुः सा हरिभर पुलकित सुतनुः सा तत्र क्षम्यतां ललितलहरिभर क्षम्यतां ललितलहरिभर यमुनायां लहर्यः सन्ति तत्र ये याः ऊर्मयः सन्ति ताः सर्वाः अपि ललिताः ऊर्मयः तस्यां दृश्यन्ते ताभिः एषा पुलकित तनुः वर्तते तादृशी अहिमकिरणजा कस्य चेतः न हरति क्रौञ्चपदाली चित्रिततीरा मदकलखगकुलकलकलरुचिरा फुल्लसरोज श्रेणिविलासा मधुमुदित मधुपरवरभसकरी फेनविलास प्रोज्वलहासा ललितलहरिभरपुलकितसुतनुः पश्य हरेऽसौ कस्य न चेतो हरति तरलगतिरहिमकिरणजा एषा जातिः षड्विंशत्यक्षर युक्ता उत्कृति इति अन्तिमा जातिः अस्याः ऊर्ध्वं दण्डकानि एव भवन्ति न पद्यानि पद्यान्येव परन्तु तानि दण्डकानि इत्युच्यन्ते भुजंग विजृम्भितम् इति उत्कृत्याम् एकं वृत्तम् वस्वीशाश्वच्छेदोपेतं मम तनयुगनरसलगैर्भुजंग विजृम्भितं वस्वीशाश्वच्छेदोपेतं मम तनयुगनरसलगैर्भुजंग विजृम्भितं कुत्र यतिः वसवः अष्टौ ईशाः वसु ईशाः एकादश रुद्राः अस्मात् ईश शब्देन एकादश संख्या गृह्यते अश्वाः सप्त एकादशसु सप्तसु च यतिः श्लोकं पठामः हेलोदञ्चन्यञ्चत्पाद प्रकटवकटनटनभरो रणत्करतालकः प्रचारुप्रेङ्खचूडाबर्हः श्रुतितरलस्तरङ्गितहारधृत् त्रस्यन्नाः स्त्रीभिर्भक्त्या मुकुलितकरकमलयुगं कृतस्तुतिरच्युतः
पायान्नश्छिन्दन् कालिन्दी ह्रदकृत निजवसति बृहद्भुजङ्गविजृम्भितम् भुजङ्गविजृम्भितम् गणाः हेलो दञ्चन्यञ्चत् सर्व गुरवः सर्वे गुरवः एव हेलोदञ्चन्यञ्चत् सर्वगुरुः आदौ पादप्र आदिगुरुः क्षम्यतां पादप्र अन्तलघुः तगणः कटव नगणः कटनगणः कटव कटनटनभ मम तनयुग नयुग न नाम नगणद्वयं पुनः एकः नगणः तस्मात् त्रयो नगणाः आगच्छन्ति कटव कटनटनभ ततः नगणानन्तरम् एकः रगणः रोरण मध्य लघुः अत्र अयं संयुक्तः तस्मात् लघुः रगणः करता अन्तगुरुः सः लकः लगैः नाम एकः गुरुः अन्ते च एकः लघुः अन्ते एकः गुरुः इति अस्य अत्र भुजङ्गविजृम्भिते क्रमः भवति हेलोदञ्चन्यञ्चत् पादप्रकट भरो नटन भरो रत्करतालकः चारुप्रेङ्खचूडा बर्हः श्रुतितरलनवैसरङ्गितहारधृत् त्रस्यन्नाः स्त्रीर्भक्त्या मुकुलित करकमलयुगं कृत श्रुतिरच्युतः आयान्नश्छिन्दन् कालिन्दी ह्रदकृत निजवसति भुजङ्गविजृम्भितम् बद्धम् कः पायात् अच्युतः पायात् कः कालिन्दी ह्रदकृत निजवसतिः बृहद्भुजङ्गविजृम्भितं हेलोदञ्चन्यञ्चत् पादप्रकट पादप्रकट वकट नटन भरः रणत्करतालकः एतानि कृष्णस्य विशेषणानि पादप्रकट वकट नटन भरः विशेषेण नटनं करोति विशेष नटन भरः कथं सः नटनं करोति पादाभ्यां सः नटनं करोति तस्य पादौ हेलोदञ्चन्यञ्चत् नाम हेलया हेला नाम लीला उदञ्चन्यञ्चत् नाम ऊर्ध्वं गच्छन्ति ऊर्ध्वं गच्छतः अधः आगच्छतः एवं पादाभ्यां नटनभरः उत्कृष्टनटनं करोति कृष्णः विशेषनटनं करोति रणत्करतालकः रणत् नाम शब्दयुक्त करताल शब्दयुक्तः चारुप्रेङ्खचूडाबर्हः तस्य चूडाबर्हः नाम शिरसि विद्यमानं मयूरपिच्छं यद्वर्तते चारुप्रेङ्खत् नाम तत् चञ्चलं वर्तते प्रेङ्खत् नाम चञ्चलं चारु अस्ति चारु वर्तते प्रेङ्खदपि वर्तते चारु प्रेङ्खत् तस्य चूडाबर्हः श्रुतितरल नवकिसलयः तरंगित हारधृत् नाम सः हारं तस्य कण्ठे हारः विलसति श्रुतितरल नवकिसलयः तस्य कर्णाभ्यां तत्र किं दृश्यते तस्य तस्य तत्र किं दृश्यते नवकिसलयम् एव तस्य कर्णे आभरणरूपेण विद्यते श्रुतितरल नवकिसलयः नवकिसलयरूप कण्ठाभरणयुक्तः तरङ्गितहारधृत् एषः कृष्णः
कृतस्तुतिः सः कृतस्तुतिः नाम केऽपि तस्य स्तुतिं कुर्वन्ति के कुर्वन्ति तस्य स्तुतिम् इति चेत् काः कुर्वन्ति अथवा त्रस्यन् त्रस्यन्नाः स्त्रीभिः तस्य कालियः अस्ति कालियस्य पत्न्यः सन्ति तस्य पत्नीभिः कृतस्तुतिः अच्युतः कथं ते ताः स्तुतिं कुर्वन्ति मुकुलितकरकमलयुगं नाम तासां करकमलयुगं मुकुलितं वर्तते नाम अञ्जलिमुद्रां कुर्वन्तः अथवा याचनां कुर्वन्तः एवं रूपेण कुर्वत्यः कालियस्य याः भार्याः सन्ति ताभिः कृतस्तुतिः एषः अच्युतः कालिन्दी ह्रदकृत निज वसति बृहद्भुजङ्ग विजृम्भितं छिन्दन् कालिन्दी ह्रदे यमुनायाः ह्रदे कृतनिवसतिः नाम यमुनायाः कश्चित् ह्रदः कालियेन स्वगृहरूपेण निजवसतिः कृतः तत्र बृहद्भुजङ्गः कः कालियः एव तस्य विजृम्भितं नाम चेष्टितं छिन्दन् तस्य व्यवहारं तस्य चेष्टितं छिन्दन् तस्य दमनं कुर्वन् वर्तते अच्युतः सः पायात् time. So what we will do is we will stop here for today.